गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः श्रीकृष्णाय नमः वासुदेवाय नमः प्रज्वलाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः दक्षिताय नमः नरसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः उत्तिष्ठन्नमोद्वसाचाः ये धर्मं बालकाः ये ते श्रमविरोधेनां ब्रह्मकर्मसमारभेत् ॐ भोः ॐ भुवः ॐ शुभः ॐ महः ॐ जनः ॐ तपः ॐ सत्यं ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ज्योतिरसमृतं ब्रह्म पूर्ववस्त्रम् श्री भगवदाग्नेया भगवत्रीचरन्दवे शोभनेवती मुहूर्ते श्री महाविष्णुराग्नेया वर्तमानस्याद्य ब्रह्मणः देवरार्थे श्रीवराहकल्पे वैवस्वतन्त्रे कलियुगे प्रथमपादे जम्बोद्वीपे भरतवैशे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायुदिग्भागे महानद्योन् मध्यदेशे अस्मिन् वर्तमानो व्यावहारिकधर्ममानेन श्रीभ्रमणसंवत्सरे शुभपक्षे शुभदिनो शुभवासरे शुभनक्षत्र शुभयोग शुभकर्ण एवं पुनर्विशेषविशिष्टायाम् अस्यां शुभदिनो अस्य धर्मस्य गोत्रस्नानस्य गौरवसमुद्रस्य गोपालशरणस्य सत्यवतीनन्दस्य जावलीनन्दस्य धावलीनन्दस्य सहकुटुम्बानां गौतमसमुद्रस्य परिणामाशरणस्य लक्ष्मीनरसिंहनन्दस्य सहकुटुम्बानां गौतमसमुद्रस्य कृष्णमाचार्यनन्दस्य सूर्यमणिनन्दस्य ऐश्वर्यनन्दस्य हेमन्तनन्दस्य सहकुटुम्बानां ब्रह्मणिसुभद्रस्य कमलदीप्तनन्दस्य कल्याणीनन्दस्य अक्षतलक्ष्मीनन्दस्य रतिकानन्दस्य सहकुटुम्बानां सनातनभद्रस्य अशोकचारिणन्दस्य लक्ष्मीवायनन्दस्य सन्तोषकुमारनन्दस्य नवज्योतिनन्दस्य कार्तिकेयनन्दस्य आडुप्रियानन्दस्य स्वातिनन्दस्य सहकुटुम्बानां उपनयनभद्रस्य अशोकयादवनन्दस्य रूपारेणन्दस्य कौशिकनन्दस्य चूरयादवनन्दस्य सहकुटुम्बानां सुपर्णसुभद्रस्य चन्द्रमूर्तिनन्दस्य विशालेनन्दस्य सहकुटुम्बानां पालवनभद्रस्य वेङ्कटरमणनन्दस्य श्रीदेवीनन्दस्य साईमनोहरनन्दस्य साईमनोहरनन्दस्य सहकुटुम्बानां शरदरभद्रस्य नारायणानन्दस्य अन्नपूर्णानन्दस्य शशांकनन्दस्य कृष्णादयनन्द सहकुटुम्बानां बालभद्रस्य कृष्णारेड्डिनन्दस्य उमानन्दस्य साईप्रीतमरेड्डिनन्दस्य सहकुटुम्बानां त्रिकलोलभद्रस्य शरच्चन्द्ररेड्डिनन्दस्य सुप्रियानन्दस्य भगवान् रेड्डिनन्दस्य शोभानन्दस्य सहकुटुम्बानां रुद्रनभद्रस्य हर्षवर्धनरेड्डिनन्दस्य मनीषानन्दस्य हरिवर्धनरेड्डिनन्दस्य नरसिंहारेड्डिनन्दस्य इन्दुमतिनन्दस्य सहकुटुम्बानां साध्यानभद्रस्य श्रीशैलनन्दस्य विजयलक्ष्मीनन्दस्य श्रीकान्तनन्दस्य अनुषानन्दस्य वर्णिकानन्दस्य श्रीनाथनन्दस्य श्रवणनन्दस्य सहस्रनन्दस्य सहकुटुम्बानां कश्यपभद्रस्य विकास जयसिंहनन्दस्य सोनीनन्दस्य विकासनन्दस्य अभिषेकनन्दस्य सहकुटुम्बानां तिरुकुलभद्रस्य महिपालरेड्डिनन्दस्य नन्दुरानन्दस्य यशवन्तरेड्डिनन्दस्य कवितानन्दस्य सहकुटुम्बानां
सर्वचारिणाम्यस्य सुजातानाम्यस्य कृष्णानाम्यस्य बालाजीवेङ्कटनाम्यस्य सह कुटुम्बानां दामेन्द्रपुत्रस्य वेङ्कटरमणानाम्यस्य लक्ष्मीनाम्यस्य सह कुटुम्बानां अभवनस्य पुत्रस्य वंशीकृष्णनाम्यस्य हिमजानाम्यस्य सह कुटुम्बानां वैद्युतिमहाराजपुत्रस्य विजयकुमारनाम्यस्य कल्याणीनाम्यस्य कृष्णवल्लिकानाम्यस्य युवान् सूर्यनाम्यस्य सह कुटुम्बानां विपरीचक्रवर्तस्य एकाशनाम्यस्य पावनीनाम्यस्य लक्ष्मीश्रीनाम्यस्य वैभवनाम्यस्य सह कुटुम्बानां विपरीचक्रवर्तस्य एकाशनाम्यस्य पावनीनाम्यस्य लक्ष्मीश्रीनाम्यस्य वैभवनाम्यस्य सह कुटुम्बानां अक्षत्रपुत्रस्य बालशङ्करनायडुनाम्यस्य अनितानायडुनाम्यस्य रवि आनन्दनायडुनाम्यस्य अनीशानायडुनाम्यस्य सह कुटुम्बानां विपुलपालपुत्रस्य मल्लेशनाम्यस्य नागमणिनाम्यस्य परमेश्वरनाम्यस्य साहित्यनाम्यस्य माधवनाम्यस्य सह कुटुम्बानां विपल्लपुत्रस्य नागवेङ्कटसङ्गीतनाम्यस्य मौलिकानाम्यस्य न्यायचन्द्रनाम्यस्य वेङ्कटरावनाम्यस्य श्यामलानाम्यस्य सह कुटुम्बानां शनकुलपुत्रस्य नरेशनाम्यस्य नागराणीनाम्यस्य गणेश्वरनाम्यस्य कार्तिकनाम्यस्य मन्मथनाम्यस्य वनन्नानाम्यस्य सह कुटुम्बानां ऐडिपालपुत्रस्य बाबुरानाम्यस्य शिवकुमारीनाम्यस्य कृष्णकिरणनाम्यस्य कार्तिकनाम्यस्य दीप्तिमालिनाम्यस्य कियानाम्यस्य रोहितानाम्यस्य सह कुटुम्बानां अश्वनीनपुत्रस्य सत्यनारायणनाम्यस्य चन्द्रकलानाम्यस्य नवीनकुमारनाम्यस्य सुनीतानाम्यस्य सहर्षनाम्यस्य अक्षितानाम्यस्य सह कुटुम्बानां यालपलपुत्रस्य मोहनरेड्डिनाम्यस्य वाणीनाम्यस्य विष्णुशङ्करनाम्यस्य सह कुटुम्बानां चन्द्रगौडपुत्रस्य वेणुगोपालरेड्डिनाम्यस्य उमादेवनाम्यस्य हर्षवर्धनरेड्डिनाम्यस्य हरिवर्धनरेड्डिनाम्यस्य सह कुटुम्बानां पद्मनाभपुत्रस्य शिवप्रसादनाम्यस्य स्वातिनाम्यस्य सौरलेखनाम्यस्य सुब्बारावनाम्यस्य वेङ्कटरमणानाम्यस्य सह कुटुम्बानां भारद्वाजपुत्रस्य रेणानाम्यस्य शेषनाम्यस्य इन्द्रश्रीकान्तनाम्यस्य सह कुटुम्बानां कौण्डिन्यपुत्रस्य नरेन्द्रगौडनाम्यस्य हरितानाम्यस्य शशिधरगौडनाम्यस्य सतीशगौडनाम्यस्य विचलितानाम्यस्य आदित्यगौडनाम्यस्य कृतिकानाम्यस्य नयकुमारगौडनाम्यस्य अवन्तिकानाम्यस्य सह कुटुम्बानां कौण्डिन्यपुत्रस्य श्रीधरगौडनाम्यस्य राधिकानाम्यस्य सौम्यनाम्यस्य विजयसाईगौडनाम्यस्य श्राव्यानाम्यस्य सह कुटुम्बानां कौण्डिन्यपुत्रस्य नागभूषणगौडनाम्यस्य स्वरूपिणीनाम्यस्य साहित्यजागौडनाम्यस्य सङ्गीतानाम्यस्य सह कुटुम्बानां कौण्डिन्यपुत्रस्य नागभूषणगौडनाम्यस्य स्वरूपिणीनाम्यस्य साहित्यजागौडनाम्यस्य सङ्गीतानाम्यस्य सह कुटुम्बानां जगदाभरणपुत्रस्य वेङ्कटरमणमूर्तिनाम्यस्य अरुणानाम्यस्य फाल्गुनीनाम्यस्य सह कुटुम्बानां रामानुजपुत्रस्य सन्दीपनाम्यस्य श्रावणीनाम्यस्य श्रेयांसाईनाम्यस्य सह कुटुम्बानां भास्वतब्रह्मर्षिपुत्रस्य नागराजनाम्यस्य श्रीलतानाम्यस्य शिवकुमारनाम्यस्य आगर्भनाम्यस्य सह कुटुम्बानां रविकुलपुत्रस्य चन्द्रमौळीनाम्यस्य बबलादेवीनाम्यस्य पृथ्वीनाम्यस्य सुष्मानाम्यस्य निर्वीनं सह कुटुम्बानां नागस्यपुत्रस्य शान्तिस्वरूपपात्राणाम्यस्य
प्रवादिनाम्यस्य यान्नाम्यस्य धर्मब्रह्माणां मन्दकुलवद्रस्य ईश्वराणां सत्यवतीनाम्यस्य लोकेशाम्यस्य नन्दिताम्यस्य गुरुचरणाम्यस्य सहकुटुम्बानां मिहिरानाम्यस्य किशोरनाम्यस्य श्रीलतानाम्यस्य निखिलानाम्यस्य निखिलानाम्यस्य गान्धीनाम्यस्य निखिलानाम्यस्य निधिश्रेणां धर्मब्रह्माणामात्रे जगतस्य सूर्यनारायणमुद्राम्यस्य गणश्रीनाम्यस्य धर्मकुटुम्बानां लक्ष्मीवद्रस्य कनकराजनाम्यस्य श्रीनारायणस्य ऋतुनाम्यस्य सायलक्षणानां धर्मकुटुम्बानां कुलेनवद्रस्य शिवशङ्कररेड्डिनाम्यस्य जोष्णानाम्यस्य साई निशितानाम्यस्य अभिरानंद धर्मकुटुम्बानां जलकरवद्रस्य मोहनकुमारनाम्यस्य वसुधावती किरणमयनाम्यस्य धर्मेण धर्मकुटुम्बानां वसिष्ठमहर्षिवद्रस्य किरण कुमार नाम्यस्य प्रियंका नाम्यस्य इक्षिता नाम्यस्य जया रामनाथ धर्मकुटुम्बानां मार्कण्डेयवद्रस्य अच्युतानंद सभानंद संगीतानंद जयदानंद धर्मकुटुम्बानां वार्धुकसुभद्रस्य सांबशिव दीपक नाम्यस्य शैलजानाम्यस्य श्राव्यानाम्यस्य श्रुतिनाथ प्रभा देवीनाथ धर्मकुटुम्बानां वसिष्ठमहर्षिवद्रस्य साई दिनेश नाम्यस्य श्रावणी नाम्यस्य श्रीहानंद धर्मकुटुम्बानां मार्कण्डेयवद्रस्य राममोहन नाम्यस्य रेणुकानाम्यस्य साई तीर्थनाम्यस्य प्रीतिनाथ धर्मकुटुम्बानां छत्रपतिवद्रस्य सन्तोषकुमारनाम्यस्य रजितानाम्यस्य वेङ्कटम्बानां धर्मकुटुम्बानां गौतमसुभद्रस्य पट्टाभि रामाचरणाम्यस्य माधवनाम्यस्य सहकुटुम्बानां भार्गवसुभद्रस्य रविचन्द्रनाम्यस्य राम अनिलानन्द सहकुटुम्बानां आत्रेयसुभद्रस्य एयं वंशनाम्यस्य लक्ष्मी दिव्यानाम्यस्य लक्ष्मी प्रख्यानं सहकुटुम्बानां निरुवनवद्रस्य रवीन्द्रनानिकं सुभाषणाम्यस्य निहारकारिणाम्यस्य कार्तिकरणाम्यस्य रामसुब्बारेड्डाम्यस्य नागलक्ष्मीनाम्यस्य सहकुटुम्बानां काश्यपऋषभद्रस्य रोजान्यस्य विजयनंद धर्मकुटुम्बानां काश्यपऋषभद्रस्य प्रवीण कुमारनाम्यस्य उमानाम्यस्य रत्ननाम्यस्य मानसनंद धर्मकुटुम्बानां नित्यम्बेडगोत्रस्य सर्वजने भायनाम्यस्य भाग्यनाम्यस्य श्रीनिवासनाम्यस्य कवितानाम्यस्य सिद्धार्थनाम्यस्य सहस्रनाम्यस्य धर्मकुटुम्बानां सोमनाथवद्रस्य इंदिरामायनाम्यस्य मोहन शिवकुमारनाम्यस्य श्रुतिनाम्यस्य अभिषेकनंद धर्मकुटुम्बानां दुर्गोत्रस्य राजेन्द्रनाम्यस्य निर्मलानाम्यस्य नितीशनाम्यस्य प्रणेशनंद धर्मकुटुम्बानां दुर्गावद्रस्य अभिषेकनाम्यस्य रेणुकानाम्यस्य चरित्रिनाम्यस्य रेयाक्षाम्यस्य सहकुटुम्बानां भारतवद्रस्य पत्तुशनाम्यस्य अमराम्यस्य विनायकनंद धर्मकुटुम्बानां मार्कण्डेयवद्रस्य श्रीकान्तनाम्यस्य महेश्वरनाम्यस्य नक्षत्रान्यस्य अरुषं धर्मकुटुम्बानां सौरवद्रस्य विश्वनाथ तथा जगन्नाथस्य साधनानाम्यस्य श्रेयांशनाम्यस्य नीतिक्षयानंद धर्मकुटुम्बानां मध्वरेणवद्रस्य अशोककुमारनाम्यस्य शारदानाम्यस्य हरीशनाम्यस्य रुक्योयानाम्यस्य दियानाम्यस्य योगदानंद धर्मकुटुम्बानां पांडववद्रस्य बालकृष्णानाम्यस्य मंजुलानाम्यस्य गिरदानाम्यस्य तेजस्विनाम्यस्य मेधस्विनाम्यस्य देवांशं धर्मकुटुम्बानां बलगर्षवद्रस्य सत्यवतीनाम्यस्य फणिकुमारनाम्यस्य श्रीगौरीनाम्यस्य निष्करनाम्यस्य अर्जुनाम्यस्य पार्थसारथनाम्यस्य रमेश वेदानाम्यस्य श्रीरामनाथ सहकुटुम्बानां सौवारवद्रस्य दयानन्दनाम्यस्य वरलक्षणाम्यस्य वारिचरन्दनाम्यस्य नागराज योधनां सहकुटुम्बानां कुलमारवद्रस्य रोशनाम्यस्य इंदुनाम्यस्य अक्षितानाम्यस्य निष्ठानंद सहकुटुम्बानां खण्डकुलवद्रस्य साईकिरणाम्यस्य प्रतिभानाम्यस्य श्रीमुखनन्दनं सहकुटुम्बानां भूधरवद्रस्य रमेश नरसिंहानाम्यस्य विजयलक्ष्मीनाम्यस्य चन्द्रशेखरनाम्यस्य रघुनाथस्य सहकुटुम्बानां भूधरवद्रस्य गीतश्रीनाम्यस्य राजनाम्यस्य चन्द्रहासेन सहकुटुम्बानां भारतवद्रस्य रतनबालन संजय राजनाम्यस्य ऐश्वर्यनंद
गायत्री नाम दिशा महेश नाम दिशा श्रेया नाम धर्ममान कौंडिन्य गोत्रस्य जयराम नाम दिशा रानी नाम दिशा अरुण कुमार नाम दिशा गीता नाम दिशा अश्वर्धन नाम धर्ममान चंद्रमाला गोत्रस्य हरिप्रसाद रेड्डी ज्योति जितेंद्र प्रसाद जितेंद्र प्रसाद रेड्डी नाम दिशा वीरेंद्र प्रसाद रेड्डी नाम धर्ममान बलराम गोत्रस्य जयकुमार नाम दिशा लता देवी नाम दिशा आदित्य नाम दिशा आर्य नाम धर्ममान कौंडिन्य गोत्रस्य वासुदेव नाम दिशा काव्य नाम दिशा प्रणामी नाम दिशा यशस्वी नाम दिशा धर्ममान भारत गोत्रस्य हनुमंतराव नाम दिशा लक्ष्मी नाम दिशा पार्था नाम दिशा स्वाति नाम दिशा रुक्मिणी नाम दिशा आदित्य नाम धर्ममान जनार्दन गोत्रस्य रघुचारी नाम दिशा लावण्य नाम दिशा दीपक नाम दिशा पवन नाम दिशा चंद्रचारी नाम धर्ममान धनाधन गोत्रस्य लोकश्री नाम दिशा अरुण नाम दिशा वेदना नाम दिशा जयमान धर्ममान पुनर्वन गोत्रस्य कोटेश्वर राम तेजकुमार नाम दिशा वेंकटेश साई नाम दिशा यशोदानंद धर्ममान गायत्री गोत्रस्य संध्या रानी नाम दिशा रवि नाम दिशा भास्कर नाम धर्ममान बालकाय गोत्रस्य सोमय नाम दिशा रूपा देवी नाम दिशा शरण्य नाम दिशा ऋषि शरद धर्ममान शिव गोत्रस्य साई नाम दिशा हेमलता शैलजनस्य पद्मनाभ धर्ममान मुनिपाल गोत्रस्य सुधाकर रेड्डी सरोज नाम दिशा वंशी प्रशांत हरितिमेन करा देवी नाम संयुगानंद धर्ममान टंगुडोर गोत्रस्य वरुण कुमार रेड्डी सुष्मा नाम तन्विहा नाम दिशा मदन मोहन रेड्डी नाम दिशा भूलक्ष्मी देवी नाम दिशा धर्ममान कौंडिन्य गोत्रस्य धनचक्र मोहन नाम दिशा राजेश्वरी नाम दिशा हर्षवर्धन मोहन धर्ममान सरादेवोत्रस्य सिद्धार्थ नाम दिशा प्रियदर्शनी शोभा रटन धर्ममान मोहन गोत्रस्य रामगोपाल रेड्डी नाम दिशा श्रावणी नाम दिशा गोवर्धन रेड्डी नाम दिशा विजय लक्ष्मण धर्ममान मार्कंडेय गोत्रस्य वेणुगोपाल नाम दिशा वारश्री नाम दिशा विनीत नाम दिशा प्रत्यशरण धर्ममान कौनौर गोत्रस्य अच्युत नाम दिशा पद्मा नाम दिशा राजेश रेड्डी नाम दिशा नम्रतानंद धर्ममान मार्कंडेय गोत्रस्य वेणुगोपाल नाम दिशा वाणीश्री नाम दिशा विनीत नाम दिशा प्रत्यशरण धर्ममान कौनौर गोत्रस्य अच्युत रेड्डी नाम दिशा पद्मा नाम दिशा राजेश रेड्डी नाम दिशा नम्रतानंद धर्ममान गोपाल गोत्रस्य रविशंकर नाम दिशा रजनी नाम दिशा महेश नाम दिशा विजय लक्ष्मण धर्ममान अच्युत गोत्रस्य विश्वनाथ रवींद्र नाम दिशा निर्मला नाम दिशा विजय धर्ममान भारत गोत्रस्य मधुनारायण नाम दिशा निखिल नाम धर्ममान गाजपुर गोत्रस्य रामादेव नाम दिशा मोहन नाम दिशा सूर्या नाम दिशा धर्ममान कौंडिन्य गोत्रस्य श्रीहरिहर भास्कर पल्लामरा शर्मा नाम दिशा मीनाक्षी देवी नाम दिशा तेजस्वी धर्ममान टंगुटोर गोत्रस्य संतोष शेट्टी नाम दिशा उषाश्री नाम दिशा अंजलि रेड्डी प्रचंड रेड्डी धर्ममान कौंडिन्य गोत्रस्य वसंत गौड़ नाम दिशा साहित्य ज्योति नाम दिशा दीपांश गौड़ नाम दिशा दक्षिण नाम दिशा सावित्री नाम दिशा सहकुटुंबानां मुलकोट गोत्रस्य वीरा प्रवीण रेड्डी चैतन्य नाम दिशा आरुष नाम निर्वाण नाम सहकुटुंबानां शिव गोत्रस्य चंद्र कुमार नाम से चंद्र सूर्य कुमार नाम से कार्तिकेय सहकुटुंब नागेंद्र महाराष्ट्र गोत्रस्य रंजित कुमार नाम से मनीष नाम से रेणुका नाम से धीर नाम से ध्रुव नाम से गौतम कुमार धर्मकुमार गौतम सूरस्य मणिकुमार नाम से सौजन्य नाम से वेंकट नागर रितेश धर्मकुमार श्री वेंकटवतस्य राजेंद्र नाम से सुरेखा नाम से यवराम कृष्ण प्रसाद नाम से बालाजी प्रसाद नाम से कलावतन धर्मकुमार हिंदुवतस्य वीरा वेंकट नारायण वर्मा नाम से हरि नाम से सुरेश वर्मा नाम से लक्ष्मी ज्योति नाम से ऋषि नाम धर्मकुमार
सोमनाथ शिल्पान सदियानामिष्य अर्जुनं सहकुटुम्बं श्रीमद्रवप्रस्य जगन्मोहनदानामिष्य पानं सायमानसनामिष्य भारतनं सहकुटुम्बान् राजराजवत्रस्य श्रीकन्यानामिष्य सुधा राणीनामिष्य श्रीवैष्णवीनामिष्य सहकुटुम्बान् प्रेरणावत्रस्य अश्विन रेड्डिनामिष्य पावनेनामिष्य टीना रेड्डिनामिष्य रेयन शेट्टिनामिष्य सहकुटुम्बान् विधानवत्रस्य राकेशं सहकुटुम्बान् कोणावत्रस्य दुर्गा प्रसादनामिष्य सुपलक्ष्मीनामिष्य यशवंत वेंकट साई कुमार रामनिशा शामिका और के आनंद सहकुटुंबानां सुवर्ण सुभद्रस्य के मित्रनामिष्य श्रुतिरामनिशा आरुष्टामिष्य ज्ञानेश्वरं रत्नमारायणं सहकुटुंबानां परिकिगोत्रस्य अरुण कुमार रामनिशा बबीतानामिष्य गुणाध्यायनामिष्य गुणवर्धनं सहकुटुंबानां परिकिगोत्रस्य अनिल कुमार सत्य स्वप्न सुदीक्षणं दुबंजीवनं नंदकरणं सहकुटुंबानां चरिकुलो गोत्रस्य मोहन रेड्डिनामिष्य सुचितानामिष्य श्री लवणीनामिष्य श्री लक्ष्मणांचं राजा रेड्डन सहकुटुंबानां कमल गोत्रस्य रंगेगौडनामिष्य योगमनामिष्य साईराम गौडनामिष्य तुलसीराम सहकुटुंबानां चरित्रगोत्रस्य वेंकट गुरुचरण कार्तिकामिष्य मधुरिमानामिष्य महालक्ष्मी सायत्रीनामिष्य श्रीनिवास सत्यवदनं सहकुटुंबानां श्रीनिवासराव सत्यवदनामिष्य सहकुटुंबानां कापवेल गोत्रस्य राधेयनामिष्य अंजम मनामिष्य कृष्णनामिष्य गंगावरणामिष्य श्रीकांतामिष्य मरडीनामिष्य ज्योत्सनां सहकुटुंबानां पसिगामिगोत्रस्य राधाकृष्णनामिष्य ममतानामिष्य दीपकानामिष्य वैशल्यनामिष्य वेंकटरावनामिष्य लीलानामिष्य सहकुटुंबानां पशुपतिगोत्रस्य श्रीकांतनामिष्य ममतानामिष्य श्रेयानामिष्य मुकुंदनामिष्य अनुराधानां सहकुटुंबानां कौंडिन्यगोत्रस्य श्रीनिवासराव जयंती कृष्णकुमारनामिष्य केशनामिष्य श्री लक्ष्मण सहकुटुंबानां नैचरगोत्रस्य चंद्रशेखर रेड्डिनामिष्य माधुरीनामिष्य साई कृष्ण रेड्डिनामिष्य वज्रम्मानं सहकुटुंबानां पार्थिगोत्रस्य पुण्यनामिष्य हेमा लतानां सिद्धार्थ साई इंद्रनामिष्य भार्गवनामिष्य चारुभाषणामिष्य सूर्यतेजानां सहकुटुंबानां कौंडिन्यगोत्रस्य श्रीधरगौडनामिष्य रंजितानामिष्य अश्वत्थगौडनां हर्षवर्धनामिष्य प्रणयनां सहकुटुंबानां जलचक्रवर्धस्य प्रभाकर रेड्डिनामिष्य वाणीश्रीनामिष्य नागेश्वरीनामिष्य सहकुटुंबानां कौंडिन्यमुनिवर्गस्य नरसिंहानां सुमित्राणां लक्ष्मीपतिनां गीतानामिष्य वेदानामिष्य आराध्यानां सहकुटुंबानां कौंडिन्यमुनिवर्गस्य दोड्डा वेंकटेश्वरनामिष्य वेंकटरत्ननामिष्य रमेशं सहकुटुंबानां जनार्दनवर्गस्य श्रीनिवासनामिष्य पूर्णिमानामिष्य राहुलनामिष्य पूर्वनामिष्य राहुलनामिष्य रम्यश्रीनां सहकुटुंबानां मनचक्रवर्धस्य वेंकटेश्वरनामिष्य लक्ष्मणामिष्य वेंकट साई चैतन्यनां सहकुटुंबानां मुराकलवर्गस्य विजयकुमारनामिष्य नागेश्वरनामिष्य संतोष कुमारनामिष्य अनुजनामिष्य सान्वीनामिष्य श्रेयानामिष्य साईकरनामिष्य राजेश्वरनां सहकुटुंबानां मुंटवर्गस्य नागराजनामिष्य कृष्णवेणनामिष्य विनीतनामिष्य सत्तानामिष्य रमणाम्बानां सहकुटुंबानां गिरिराजनगोत्रस्य श्रीनिवासरावनामिष्य धनलक्ष्मीनामिष्य आदित्यनामिष्य पार्थसारथिनामिष्य सहकुटुंबानां कौंडिन्यवर्गस्य सुनीलनामिष्य श्रीकान्तनामिष्य धीराजनामिष्य संजनामिष्य सहकुटुंबानां वेंकटेश्वरस्य विजयगोपालनामिष्य लक्ष्मीकुमारनामिष्य शरत्चन्द्रनामिष्य लाचानां सुनीताञ्जलिनामिष्य सहकुटुंबानां सुदेशधोरेगोत्रस्य नागभूषणामिष्य ललितानामिष्य वीरेन्द्रनां सुमक्षिणामिष्य अश्वत्थामा अनीशन्द्र आद्यनामिष्य अय्याश्रनामिष्य सहकुटुंबानां वेंकटेश्वरस्य कुमाररामनामिष्य प्रशान्तनामिष्य यजुर्वेदकुमारनामिष्य वेंकटरमणानामिष्य आनन्दम्मानां सहकुटुंबानां संगमगोत्रस्य मधुसूदननामिष्य पद्मावतीनामिष्य हरिप्रसादनामिष्य मंजुलानामिष्य गगनानामिष्य चन्द्रप्रकाशं ज्योतिप्रियनामिष्य देवीशानामिष्य
सहकुटुम्बानां वैदिवानोदस्य वरेन्द्रनाम्यस्य लिङ्गारण्डाम्यस्य वसुमतीनाम्यस्य विजयभास्करनाम्यस्य हरिप्रियानाम्यस्य अन्वेरणाम्यस्य मन्वेरणाम्यस्य सहकुटुम्बानां विजयचक्रवर्तस्य करणकुमारनाम्यस्य माधवीनाम्यस्य चन्नयादित्यनाम्यस्य लिङ्गं नाम्यस्य सुभद्राणां सहकुटुम्बानां भागधारवर्तस्य लिङ्गनाम्यस्य लावणीनां सञ्जनांस्य मणिहासः सहकुटुम्बानां अण्डेश्वरवर्तस्य विवेकानन्दानांस्य लीलावतीनांस्य विक्रान्ताम्यस्य पद्मिनीनाम्यस्य मनस्विनाम्यस्य हर्षितांस्य सहकुटुम्बानां वेणुवर्तस्य माधवीनां सहकुटुम्बानां धराटिवर्तस्य शेखरनाम्यस्य धराजितानांस्य दीक्षानां सहकुटुम्बानां नवीनमहाराजवर्तस्य राजेश्वराम्यस्य पुष्पानाम्यस्य अभिषेकाम्यस्य श्रुतिप्रियाणां सहकुटुम्बानां मात्रेयवर्तस्य वेङ्कटगोपालकृष्णमूर्तिनां सत्यवाराधारसुन्दराम्यस्य वेङ्कटसूर्य अच्युतनां सुब्बानांस्य लीला हरिप्रियाणां सहकुटुम्बानां मार्कण्डेयवर्तस्य श्रीनिवासाम्यस्य मालतीनाम्यस्य रश्मिकानांस्य नितीशानां नितीकानां सहकुटुम्बानां बालपरिषदस्य वंशीकृष्णस्य रजितानां सहकुटुम्बानां काशीपुत्रस्य पट्टाभिरामाराणाम्यस्य बालसरस्वतीनाम्यस्य रविकुमारां सहकुटुम्बानां लक्ष्मीनाम्यस्य आदित्यनां सहकुटुम्बानां प्रेषणवर्तस्य नरसय्यनांस्य ललितानाम्यस्य वरुणकुमारनाम्यस्य तरुणाम्यस्य वन्दनानां सहकुटुम्बानां नक्षत्रवर्तस्य सुब्रह्मण्यनाम्यस्य पल्लवीनांस्य नव्यश्रीनां सायिशरणं सहकुटुम्बानां नक्षत्र इनाकुलवर्तस्य श्रीनिवासांस्य दिव्यानां समृद्धेनां सहकुटुम्बानां चण्डेश्वरवर्तस्य अशोकानंदस्य प्रेमलतानां राहुलांस्य राकेशां सहकुटुम्बानां श्यामलानंदस्य निर्मलाकुमाराणांस्य दिवाकरनाम्यस्य अनितानां सहकुटुम्बानां बसवेश्वरवर्तस्य रमेशकुमारानंदस्य सुमदानां कार्तिकां सहकुटुम्बानां तुम्बदरवर्तस्य कृष्णयानंदस्य निर्मलानंदस्य शिवानंदस्य सहकुटुम्बानां मात्रेयवर्तस्य आदित्यनानंदस्य आदित्यनांस्य निहारिकानंदस्य सहकुटुम्बानां मात्रे चेगौडवर्तस्य श्रीधररेड्डिनाम्यस्य प्रसन्नलक्ष्मीनाम्यस्य संतोषशेट्टिनांस्य जयशेट्टिं सहकुटुम्बानां सौरभवर्तस्य महेन्द्रयादनाम्यस्य उमाराणांस्य स्नेहानाम्यस्य सायिशरणाम्यस्य अनुष्णाम्यस्य मल्लिकार्जुनाम्यस्य पद्मानां सहकुटुम्बानां कौशिकवर्तस्य अलोककुमाराम्यस्य संगीतकुमाराणांस्य हिमालयानांस्य प्रियांशं सहकुटुम्बानां श्रीवत्सवर्तस्य श्रीकुमाराम्यस्य महतीनांस्य सन्दीपां सहकुटुम्बानां धनार्दवर्तस्य बालयनाम्यस्य जनाबाईनाम्यस्य अनन्तनाम्यस्य सौजन्यनाम्यस्य तनुश्रीलक्ष्मीनाम्यस्य नवविकानाम्यस्य मल्लिकाश्रीलक्ष्मीनाम्यस्य सहकुटुम्बानां रतनाम्यस्य राजेश्वराणां सहकुटुम्बानां चित्रवर्तस्य नक्षत्राणाम्यस्य सप्तानाम्यस्य लक्ष्मीकान्ताम्यस्य हेमन्ताम्यस्य लक्ष्मीसायनाम्यस्य गौरवनाम्यस्य सहकुटुम्बसनाथवर्तस्य बालयनांस्य जनाभवनस्य आनन्दाम्यस्य सौजन्यनाम्यस्य तनुश्रीलक्ष्मी मौलिकश्रीलक्ष्मी सहकुटुम्बानां श्री भगवतान्येय भगवद्विद्यानां प्राणसंजयन्ति देवी पत्न्यादा पूजां करिष्यामि ध्यानम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणवसन् देवात्रयामि ध्यानप्रियं यावाहयामि सिंहासनात्मकिदन्नप्रियं पादयोः पाद्यमात्रयोः अर्घ्यमुखेशः आचमनं यं शुद्धस्य स्नानं पश्चात् पुष्पाणि समर्पयामि धीमार्जनः यज्ञोपवीतार्थं करुणार्थम् अक्षतानि समर्पयामि धीमार्जनः नानाविधपरिमलपत्रपुष्पपूजा करिष्ये ओम श्रीमाते नमः प्रकृते नमः विघ्नते नमः विद्याय नमः श्रद्धाय नमः विभवते नमः श्रव्ये नमः परमात्मनाय नमः वाचे नमः पद्मालयाय नमः पद्माय नमः हृदये नमः स्वाहाय नमः प्रधाय नमः सुधाय नमः संज्ञाय नमः हिरण्मयाय नमः लक्ष्मी नमः नित्यपुष्टाय नमः महावर्ते नमः राजते नमः द्वितीय नमः दीर्घाय नमः वसुधाय नमः वसुधारिणे नमः वराय नमः कान्ताय नमः कामाक्षे नमः क्रोधसम्भवाय नमः अनुग्रहप्रदाय नमः बुद्धये नमः अनघाय नमः अशोकाय नमः हरिवल्लभाय नमः अमृताय नमः दीर्घाय नमः कृष्णाय नमः गायत्रीनाशिने नमः वेदपुष्करणे नमः शान्ताय नमः शुक्लाम्बराय नमः प्रिये नमः भास्कर्ये नमः बिल्वनिलयाय नमः परालोहाय नमः सत्पिण्ये नमः वसुन्धराय नमः उदाराङ्गाय नमः हरिण्ये नमः हेममालिन्ये नमः अनदान्यगत्ये नमः सिद्धये नमः शैलसौम्याय नमः
समुद्रतनयाय नमः विजयाय नमः मङ्गलादेव्यै नमः विष्णुवाक्ष्यस्थलस्थिताय नमः नारायण समाश्रिताय नमः दारिद्र्याविषिणे नमः सर्वभद्रावाहिन्ये नमः नवदुर्गाय नमः महाकाल्ये नमः ब्रह्मा विष्णु शिवात्मकाय नमः त्रिकालज्ञानसम्पन्नाय नमः गणेश्वर्ये नमः वाङ्केतवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः सिद्धराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः श्रीकृष्णाय नमः वासुदेवाय नमः अर्जुनाय नमः निरुद्धाय नमः केशवोत्तमाय नमः मधुक्षिताय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः ओम जातवेदस्य नमः मतमन्त्रादि यदादिदादि वेदः तदास्परजदुर्गानिस्वानादेव सुन्दरिता यज्ञेः रामज्ञवर्णान्दवदाद्वन्दे मयोदये ब्रह्मपदे कृष्णाकं कृष्णादेवेकं शरणमहं प्रपद्ये सदरदितरदे नमः नेत्रं वारयानम्य अस्मान् स्वस्ति वेददुर्गा यविष्णाः ओष्टपृथ्वी बहुलान पूर्वे भवागायतनयायतयोः विश्वानिनो दुर्गः जातवेदस्य नन्दभाव दुरितादिपरिशे अग्ने त्रिवन्मनसा पुराणोऽस्माकं भोस्तविदा करुणां प्रधानान्नमुग्रमण्डिकुं पुनर्वासं सहजनान्तो दुर्गाय सा चामदेव अधिकार्तिके प्रब्दोषिकामेभ्यो हरेश्वराञ्च होता नव्यचरति स्वांशाग्ने नमोऽग्ने स्वास्मभ्यन्तसो भगवाय विश्वा गोविन्दमय्याय तन्नमेयेन्द्र विश्वम् अनुदन्तरेमागन्तुष्टमहितं प्रदानं वैष्णवीं लोक इहमानयन्तां कात्यायनाय विद्महे पञ्चभुवाय धीमहि तन्नो दुर्गे प्रचोदयात् शान्तिः सर्वमङ्गलमङ्गल्ये सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणी नमोऽस्तुते ॐ श्रीमात्रे महाराजा ब्रह्मणपत्रं भूजान्तमर्पयामि धूपम् ताम्बूलातं हस्तनृत्यं मन्दरनीराजनम्
शुद्ध आसने समर्पयामि ओम श्रीमात्रे नमः प्रथमं मंत्रपुष्पं नारायण विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् महादेवाय विद्महे विष्णुमूर्तिः तन्नो लक्ष्मी प्रचोदयात् विद्महे कन्याकुमारी तन्नो लक्ष्मी प्रचोदयात् सर्वज्ञानम् ईश्वर सर्वभूतानां ब्रह्मादिपति ब्रह्माणोपति ब्रह्मा शिवमे अस्तु सदा शिवं वेदोक्तसुवर्णदिव्यां मध्यमसूर्य प्रदक्षिण नमस्कार साष्टांग नमस्कार अपराध नमस्कार पूजा नमस्यामि अत्रहीनं नाहीनं भक्तिहीनं कामेश्वरेण पुण्यं यादिवानि भोगम् तस्मै देवाय षोडशोपचार पूजां समर्पयामि